नमस्कारः। तृतीय प्रश्न सुभाषित श्लोक संपूर्ण विवरण। सुभाषितम् दम्भेन लोभेन प्रिया प्रिया वा प्राये विनीते जन एव सर्वः वैराग्यतः तृ आहृदयं विनीतं नरं वरं दुर्लभमेव मन्ये। पदच्छेद दम्भेन लोभेन प्रिया प्रिया वा प्रायः विनीतः जनः एव सर्वः वैराग्यतः तु आहृदयं विनीतं नरं वरं दुर्लभम् एव मन्ये। अत्र सन्धिपदानि वैराग्यतः तु आहृदयं वैराग्यस्त्वाहृदयं दुर्लभम् एव दुर्लभमेव। समासः विनीतं नरं विनय संपन्न नरः यस्य सः। विशेषण पूर्वपद कर्मधारय समासम्। वैराग्यस्त्वाहृदयं वैराग्यपूरित हृदयं विशेषण पूर्वपद कर्मधारय समासम्। संस्कृत्यादार्थं दम्भेन गर्वेण लोभेन लोभेन भयेन प्रिया लज्जसहित वा प्रायः यौवनः विनीतः विनयसम्पन्नः जनः नरः एवः सर्वः वैराग्यतः विरागभावतः आहृदयं पूर्णहृदयं वरं श्रेष्ठं नरं नरः दुर्लभम् अलभ्यम् एव। स्वस्ति। नमस्कारः। धन्यवादः।